ओम श्रीमन्गणाधिपतये नमः। ओम आनो भद्राः क्रतवो यन्तु विश्वतो अदब्धाशो अपरिताश उद्भिदः देवा नो यथा सदमिदवृदे ओषन्न प्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासुमतिर्यजूयतां देवानाग्वं रातिरविनो निवर्ततां देवानाग्वं शक्यमुपसेदिमा वयं देवान आयुः प्रतिरं तु जीवसे तान् पूर्वयानि विदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रिधं अर्यमणं वरुणग्वं सोमस्विना सरस्वती नः सुभगामयस्करत् तन्नो वातो मयो भू वातो भेषजं तन्माता पृथ्वी तत्पिता द्योः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं ग्रीष्णया युवम् तमीशानं जगतस्तस्तुष्पतिं धियं जिन्वमषे उमहे वयं पूषानो यथा वेदशाम सदभिदे रक्षिता पायुरदब्ध स्वस्तये स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नक्ता रक्षयो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु पृषदश्वामरुतः वृष्णिमातरः शुभं यावानो विदथे सुजग्मयः अग्निजिह्वामनवः सूरचक्षसो विश्वेनो देवा अवशागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः अस्थिरेङ्गैस्तुष्टुवाग्वं सस्तनूभिर्व्यशेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा यत्रा नश्चकरा जरशन्तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्या रिरिषतायुर्गन्तोः अदितिरद्योरदितिरन्तरिक्षमदितिरमाता शपिता शपुत्र विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् योः शान्ति अन्तरिक्षग्वं शान्तिः पृथ्वी शान्तिरापः शान्तिरोषधयः शान्ति वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वग्वं शान्ति शान्तिरेव शान्ति क्षमा शान्तिरेधि यतो यतः शमीहसे ततो नो अभयं कुरु
संज्ञः कुरु प्रजाभ्यो अभयं नो पशुभ्यः सुशान्तिर्भवतु। श्रीमन्गणाधिपतये नमः। श्रीलक्ष्मीनारायणाभ्यां नमः। उमा महेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। शचि पुरंदराभ्यां नमः। मातृपितृचरणकमलेभ्यो नमः। इष्ट देवताभ्यो नमः। कुल देवताभ्यो नमः। ग्राम देवताभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। ओम सिद्धि बुद्धि सहिताय श्रीमन्गणाधिपतये नमः। शंखश्च कदन्तश्च कपिलो गजकर्णकः लंबोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचंद्रो गजाननः द्वादशैतानि नामानि यः पठे चूर्णयादपि विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। अविसिद्ध्यर्थसिद्ध्यर्थं पूजितो यः सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषाम् अमंगलम् येषां हृदयस्थो भगवान् मंगलायतनं हरिः। तदेव लग्नं सुदिनं तदेव ताराबलं चंद्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते तेङ्घ्रियुगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्री विजयो भूतिर्ध्रुवा नीतिरमतिर्मम। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृतेः सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिम्। सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वराः देवादिसन्तु नः सिद्धि ब्रह्मेशान जनार्दनाः। विश्वेशं माधवं गुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गंगां भवानी मणिकर्णिकाम्। वक्रतुंड महाकाय कोटि सूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा।